ग्रामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारं तं श्रीकृष्णं हृदि चिन्तये। लिखामि सहजानन्द स्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षापत्रिं वृत्तालय स्थितः रात्रौ रामप्रतापेच्छा रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधो सुतो मुकुन्दानन्दमुख्याश्च नैष्ठिका ब्रह्मचारिणः गृहस्थाश्च मया राम भट्टाद्याये मदाश्रयाः सधवा विधवा योषा याश्च मच्छिष्यतां गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि स्वधर्मरक्षिकामेते सर्वैर्वाच्याः सदाशिषः श्रीमन्नारायण स्मृत्या सहिताः शास्त्रसम्मताः एकाग्रेण